अथ श्रीलक्ष्मीसहस्रनामस्तोत्रम्। श्रीगणेशाय नमः। हरिः ॐ। नाम्नां साष्टसहस्रं च ब्रूहि गार्ग्यमहामते महालक्ष्म्या महादेव्या भुक्तिमुक्त्यर्थसिद्धये। गार्ग्य उवाच। सनत्कुमारमासीनं द्वादशादित्यसन्निभम् अपृच्छयन् योगिनो भक्त्या योगिनामार्थसिद्धये। सर्वलौकिककर्मभ्यो विमुक्तानां हिताय वै भुक्तिमुक्तिप्रदं जप्य मनुब्रूहि दयानिधे। सनत्कुमार भगवन् सर्वज्ञोऽसि विशेषतः अस्तिह्यसिद्धये नृणां क्षिप्रधर्मार्थसाधनम्। खिद्यन्ति मानवाः सर्वे धनाभावेन केवलं सिद्ध्यन्ति धनिनोऽन्यस्य नैव धर्मार्थकामनाः। दारिद्र्यध्वंसिनी नाम केन विद्या प्रकीर्तिता केन वा ब्रह्मविद्यापि केन मृत्युविनाशिनी। सर्वासां सारभूतैका विद्यानां केन कीर्तिता प्रत्यक्षसिद्धिधा ब्रह्मन् तामचक्ष्वादयानिधे। सनत्कुमार उवाच। साधु पृष्टं महाभागास् सर्वलोकहितैषिणः महातामेष धर्मश्च नान्येषामिति मे मतिः। ब्रह्मविष्णुमहादेव महेन्द्रादिमहात्मभिः सम्प्रोक्तं कथयाम्यद्य लक्ष्मीनामसहस्रकम्। यस्योच्चारणमात्रेण दारिद्र्यान्मुच्यते नरः किं पुनस्तज्जपाजापि सर्वेष्ठार्थनवाप्नुयात्। अस्य श्रीलक्ष्मीदिव्यसहस्रनामस्तोत्रमहामन्त्रस्य आनन्दकर्दमचिक्लितेन्दिरासुतादयो महात्मानो महर्षयः अनुष्टुप्छन्दः विष्णुमायाशक्तिः महालक्ष्मीः परा देवता श्रीमहालक्ष्मी प्रसादद्वारा सर्वेष्ठार्थसिद्ध्यर्थे जपे विनियोगः। श्रीमित्यादिषडङ्गन्यासः। ध्यानम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशम्। पूर्णेन्दुवदनां दिव्य रत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्याये चन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयाम्। दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीं यथोपदेशं जपित्वा यथाक्रमं देव्यै समर्पय। ततः शाम्भवी मुद्रया लक्ष्मीमनुसन्धाय नामसहस्रं जपेत्। हरिः ॐ। नित्यागतानन्तनित्या नादिनी जनरञ्जनी नित्यप्रकाशिनी चैव स्वप्रकाशस्वरूपिणी महालक्ष्मीर्महाकाली महाकन्या सरस्वती भोगवैभवसन्धात्री भक्तानुग्रहकारिणी। ईशावास्या महामाया महादेवी महेश्वरी। हृल्लेखा परमाशक्तिर्मातृका बीजरूपिणी। नित्यानन्दा नित्यबोधा नादिनी जनमोदिनी। सत्यप्रत्ययनी चैव स्वप्रकाशात्मरूपिणी। त्रिपुरा भैरवी विद्या हंसा वागीश्वरी शिवा। वाग्देवी च महारात्रिः कालरात्रिस्त्रिलोचना। भद्रकाली कराली च महाकाली तिलोत्तमा। काली करालवक्त्रान्ता कामाक्षी कामदा शुभा। चण्डिका चण्डरूपेशा चामुण्डा चक्रधारिणी। त्रैलोक्यजयिनी देवी त्रैलोक्यविजयोत्तमा। सिद्धलक्ष्मीः क्रियालक्ष्मीर्मोक्षलक्ष्मीः प्रसादिनी। उमा भगवती दुर्गा चान्द्री दाक्षायणी शिवा। प्रत्यङ्गिराधरा बेला लोकमाता हरिप्रिया। पार्वती परमा देवी ब्रह्मविद्याप्रदायिनी। अरूपा बहुरूपा च विरूपा विश्वरूपिणी। पञ्चभूतात्मिका वाणी पञ्चभूतात्मिका परा। काली मा पञ्चिका वाग्मी हविः प्रत्याधिदेवता। देवमाता सुरेशाना देवगर्भाम्बिका धृतिः। साङ्ख्या जातिः क्रिया शक्तिः प्रकृतिर्मोहिनी मही। यज्ञविद्या महाविद्या गुह्यविद्या विभावरी। ज्योतिष्मती महामाता सर्वमन्त्रफलप्रदा। दारिद्र्यध्वंसिनी देवी हृदयग्रन्थिभेदिनी। सहस्रादित्यसङ्काशा चन्द्रिका चन्द्ररूपिणी। गायत्री सोमसम्भूतिः सावित्री प्रणवात्मिका। शाङ्करी वैष्णवी भ्रामी सर्वदेवनमस्कृता। सेव्यदुर्गा कुबेराक्षी करवीरनिवासिनी। जया च विजया चैव जयन्ती चापराजिता। कुब्जिका कालिका शास्त्री वीणा पुस्तकधारिणी। सर्वज्ञशक्तिः श्रीशक्तिर्ब्रह्मविष्णुशिवात्मिका। इडा पिङ्गलिका मध्य मृणाली तन्त्रुरूपिणी। यज्ञेशानी प्रथा दीक्षा दक्षिणा सर्वमोहिनी। अष्टाङ्गयोगिनी देवी निर्बीजध्यानगोचरा। सर्वतीर्थस्थिता शुद्धा सर्वपर्वतवासिनी। वेदशास्त्रप्रमादेवी षडङ्गादिपदक्रमा। शिवा धात्री शुभानन्दा यज्ञकर्मस्वरूपिणी। व्रतिनी मेनका देवी ब्रह्माणि ब्रह्मचारिणी। एकाक्षरपरा तारा भवबन्धविनाशिनी। विश्वम्भरा धराधारा निराधाराधिक्स्वरा। राकाकुहुरमावास्या पूर्णिमानुमतिर्धृतिः। सिनीवाली शिवावश्या वैश्वदेवी पिशङ्गिला। पिप्पला च विशालाक्षी रक्षोघ्नी वृष्टिकारिणी। दुष्टविद्राविणी देवी सर्वोपद्रवनाशिनी। शारदा शरसन्धाना सर्वशस्त्रस्वरूपिणी। युद्धमध्यस्थिता देवी सर्वभूतप्रभञ्जनी। अयुद्धा युद्धरूपा च शान्ता शान्तिस्वरूपिणी। गङ्गा सरस्वती वेणी यमुना नर्मदा पगा। समुद्रवसना वासा ब्रह्माण्डश्रोणिमेखला। पञ्चवक्त्रा दशभुजा शुद्धस्फटिकसन्निभा। रक्ता कृष्णा सीता पीता सर्ववर्णा निरीश्वरी। कालिका चक्रिका देवी सत्या तु वटुका स्थिता। तरुणी वारुणी नारी ज्येष्ठा देवी सुरेश्वरी। विश्वम्भरा धरा कर्त्री गलार्गलविभञ्जनी। सन्ध्या रात्रिर्दिवा ज्योतिस्ना कला काष्ठा निमेषिका। ऊर्वी कात्यायनी शुभ्रा संसारार्णवतारिणी। कपिला कीलिका शोका मल्लिका नवमल्लिका। देविका नन्दिका शान्ता भञ्जिका भवभञ्जिका। कौशिकी वैदिकी देवी सौरी रूपाधिकातिबा। दिग्वस्त्रा नववस्त्रा च कन्यका कमलोद्भवा। श्रीसौम्यलक्षणातीत दुर्गा सूत्रप्रबोधिका। श्रद्धा मेधा कृतिः प्रज्ञा धारणा कान्तिरेव च। श्रुतिस्मृतिर्धृतिर्धन्या भूतिरिष्टिर्मनीषिणी। विरक्तिव्यापिनी माया सर्वमाया प्रभञ्जनी। माहेन्द्री मन्त्रिणी सिंही चेन्द्रजालस्वरूपिणी। अवस्थात्रयनिर्मुक्ता गुणत्रयविवर्जिता। ईशनात्रयनिर्मुक्ता सर्वरोगविवर्जिता। योगिध्यानान्तगम्या च योगध्यानपरायणा। त्रयीशिखा विशेषज्ञा वेदान्तज्ञानरूपिणी। भारती कमला भाषा पद्मा पद्मावती कृतिः। गौतमी गोमती गौरी ईशाना हंसवाहनी। नारायणी प्रभाधारा जाह्नवी शङ्करात्मजा। चित्रघण्टा सुनन्दा श्रीर्मानवी मनुसम्भवा। स्तम्भिनी क्षोभिनी मारी भ्रामिणी शत्रुमारिणी। मोहिनी द्वेषिणी वीरा अघोरा रुद्ररूपिणी। रुद्रैकादशिनी पुण्या कल्याणी लाभकारिणी। देवदुर्गा महादुर्गा स्वप्नदुर्गाष्टभैरवी। सूर्यचन्द्राग्निरूपा च ग्रहनक्षत्ररूपिणी। बिन्दुनादकलातीता बिन्दुनादकलात्मिका। दशवायुजयाकारा कला षोडशसंयुता। काश्यपी कमला देवी नादचक्रनिवासिनी। मृडाधारा स्थिरा गुह्या देविका चक्ररूपिणी। अविद्या शार्वरी भुञ्जा जम्भासुरनिबर्हिणी। श्रीकाया श्रीकला शुभ्रा कर्मनिर्मूलकारिणी। आदिलक्ष्मीर्गुणाधारा पञ्चब्रह्मात्मिका परा श्रुतिर्ब्रह्ममुखावासा सर्वसम्पत्तिरूपिणी मृतसञ्जीविनी मैत्री कामिनी कामवर्जिता निर्वाणमार्गदा देवी हंसिनी काशिका क्षमा सपर्या गुणिनी भिन्ना निर्गुणा खण्डिता शुभा स्वामिनी वेदिनी शक्या शाम्बरी चक्रधारिणी दण्डिनी मुण्डिनी व्याघ्री शिखिनी सोमसंहतिः चिन्तामणिश्चिदानन्दा पञ्चबाणाग्रबोधिनी बाणश्रेणिः सहस्राक्षी सहस्रभुजपादुका सन्ध्यावालिस्त्रिसन्ध्याख्या ब्रह्माण्डमणिभूषणा वासवी वारुणी सेना कुलिका मन्त्ररञ्जनी जितप्राणस्वरूपा च कान्ता काम्यवरप्रदा मन्त्रब्राह्मणविद्यार्था नादरूपा हविष्मती आथर्वणी श्रुतिशून्या कल्पनावर्जिता सती सत्ता जातिः प्रमामेया प्रमतिः प्राणदा गतिः अवर्णा पञ्चवर्णा च सर्वदा भुवनेश्वरी त्रैलोक्यमोहिनी विद्या सर्वभर्तृक्षराक्षरा हिरण्यवर्णा हरिणी सर्वोपद्रवनाशिनी कैवल्यपदवीरेखा सूर्यमण्डलसंस्थिता सोममण्डलमध्यस्था वह्निमण्डलसंस्थिता वायुमण्डलमध्यस्था व्योममण्डलसंस्थिता चक्रिका चक्रमध्यस्था चक्रमार्गप्रवर्तिनी कोकिलाकुलचक्रेशा पक्षतिः पङ्क्तिपावनी सर्वसिद्धान्तमार्गस्था षड्वर्णावरवर्जिता शररुद्रहराहन्त्री सर्वसंहारकारिणी पुरुषा पौरुषी तुष्टिः सर्वतन्त्रप्रसूतिका अर्धनारीश्वरी देवी सर्वविद्याप्रदायिनी भार्गवी याजुषी विद्या सर्वोपनिषदा स्थिता व्योमकेशाखिलप्राणा पञ्चकोशविलक्षणा पञ्चकोशात्मिका प्रत्यक् पञ्चब्रह्मात्मिका शिवा जगज्जराजनित्री च पञ्चकर्मप्रसूतिका वाग्देव्याभरणाकारा सर्वकाम्या स्थितिस्थितिः 18 चतुष्षष्ठी पीठिका विद्यया युता कालिका कर्षणश्यामा यक्षिणी किन्नरेश्वरी केतकी मल्लिका शोका वाराही धरणी ध्रुवा नारसिंही महोग्रास्या भक्तानामार्तिनाशिनी अन्तर्बला स्थिरा लक्ष्मीर्जरामरणनाशिनी श्रीरञ्जिता महामाया सोमसूर्याग्निलोचना अदितिर्देवमाता च अष्टपुत्राष्टयोगिनी अष्टप्रकृतिरष्टाष्ट विभ्राजद्विकृताकृतिः दुर्भिक्षध्वंसिनी देवी सीता सत्या च रुक्मिणी ख्यातिजा भार्गवी देवी देवयोनिस्तपस्विनी शाकम्भरी महाशोणा गरुडोपरि संस्थिता सिंहगा व्याघ्रगा देवी वायुगा च महाद्रिगा अकारादिक्षकारान्ता सर्वविद्याधिदेवता मन्त्रव्याख्याननिपुणा ज्योतिःशास्त्रैकलोचना। इडा पिङ्गलिका मध्या सुषुम्ना ग्रन्थिभेदिनी। कालचक्रश्रयोपेता कालचक्रस्वरूपिणी। वैशारदी मतिश्रेष्ठा वरिष्ठा सर्वदीपिका। वैनायकी वरारोहा श्रोणी वेला बहिर्वलिः। जम्भिनी जृम्भिनी जृम्भकारिणी गणकारिका। शरणी चक्रिकानन्ता सर्वव्याधिचिकित्सकी। देवकी देवसङ्काशा वारिधिः करुणाकरा। शर्वरी सर्वसम्पन्ना सर्वपापप्रभञ्जनी। शिल्पवैचिन्त्यविद्योता सर्वतो भद्रवासिनी। अचिन्त्यलक्षणाकारा सूत्रभाष्य निबन्धना। सर्ववेदार्थसम्पत्तिः सर्वशास्त्रार्थमातृका। अकारादिक्षकारान्त सर्ववर्णकृतस्थला। सर्वलक्ष्मी सदानन्दा सारविद्या सदाशिवा। सर्वज्ञा सर्वशक्तिश्च खेचरी रूपगोच्छ्रिता। अणिमादिगुणोपेता पराकाष्ठा परागतिः। हंसयुक्तविमानस्था हंसारूढा शशिप्रभा। भवानी वासना शक्तिराकृतिस्थाखिलाखिला। तन्त्रहेतुर्विचित्राङ्गी व्योमगङ्गा विनोदिनी। वर्षा च वार्षिका चैव ऋग्यजुस्सामरूपिणी। महानदी नदी पुण्या गण्यपुण्यगुणक्रिया। समाधिगतलभ्यार्था श्रोतव्या स्वप्रिया गृणा। नामाक्षरपरा देवी उपसर्गनखाञ्चिता। निपातोरुद्वयी जङ्घा मातृका मन्त्ररूपिणी। आसीना च शयना च तिष्ठन्ति धावनाधिका। लक्ष्यलक्षणयोगाढ्या ताद्रूप्यगणनाकृतिः। सैकरूपा नैकरूपा सेन्दुरूपा तदाकृतिः। समासतधिताकारा विभक्तिवचनात्मिका। स्वाहाकारा स्वधाकारा श्रीपत्यार्धाङ्गनन्दिनी। गम्भीरा गहना गुह्या योनिलिङ्गार्धधारिणी। शेषवासुकि संसेव्या चशालवरवर्णिनी। कारुण्याकारसम्पत्तिः कीलकृन्मन्त्रकीलिका। शक्तिबीजात्मिका सर्वमन्त्रेष्ठाक्षयकामना। आग्नेयी पार्थिवा आप्या वायव्या व्योमकेतना। सत्यज्ञानात्मिकानन्दा ब्राह्मी ब्रह्मसनातनी। अविद्या वासना माया प्रकृतिः सर्वमोहिनी। शक्तिधारणशक्तिश्च चिदचिच्छक्तियोगिनी। वक्त्रारुणा महामाया मरीचिर्मदमर्दिनी। विराट् स्वाहा स्वधा शुद्धा निरूपास्तिः सुभक्तिगा। निरूपिता द्वयी विद्या नित्या नित्यस्वरूपिणी। वैराजमार्गसञ्चारा सर्वसत्पथदर्शिनी। जालन्धरी मृडानी च भवानी भवभञ्जनी। त्रैकालिकज्ञानतन्तुस्त्रिकालज्ञानदायिनी। नादातीता स्मृतिः प्रज्ञा। धात्रीरूपा त्रिपुष्करा पराजिता विधानज्ञा विशेषितगुणात्मिका हिरण्यकेशिनी हेम ब्रह्मसूत्रविचक्षणा असङ्ख्येयपरार्धान्त स्वरव्यञ्जनवैखरी मधुजिह्वा मधुमती मधुमासोदया मधुः माधवी च महाभागा मेघगम्भीरनिस्वना ब्रह्मविष्णुमहेशादि ज्ञातव्यार्थविशेषगा नाभौ वह्निशिखाकारा ललाटे चन्द्रसन्निभा भ्रूमध्ये भास्कराकारा सर्वताराकृतिर्हृदि कृतिकाधिभरण्यन्त नक्षत्रेष्ठयार्चितोदया ग्रहविद्यात्मिका ज्योतिर्विन्मतिजीविका ब्रह्माण्डगर्भिणी बाला सप्तावरणदेवता वैराज्योत्तमसाम्राज्या कुमारकुशलोदया बगाला भ्रमराम्बा च शिवदूती शिवात्मिका मेरुविन्ध्याधिसंस्थाना काश्मीरपुरवासिनी योगनिद्रा महानिद्रा विनिद्रा राक्षसाश्रिता सुवर्णदा महागङ्गा पञ्चाख्या पञ्चसंहतिः सुप्रजाता सुवीरा च सुपोषा सुपतिः शिवा सुगृहा रक्तबीजान्ता हतकन्धर्पजीविका समुद्रव्योममध्यस्था समबिन्दुसमाश्रया सौभाग्यरसजीवात्तुस्सारासारविवेकदृक् त्रिवल्यादिसुपोषाङ्गा भारती भरताश्रिता नादब्रह्ममयी विद्या ज्ञानब्रह्ममयी परा ब्रह्मनाडीनिरोतिश्च ब्रह्मकैवल्यसाधनम् कालिकेयमहोदारा वीर्यविक्रमरूपिणी वडभाग्निशिखावक्त्रा महाकबलतर्पणा महाभूता महादर्पा महासारा महाक्रतुः पञ्चभूतमहाग्रासा पञ्चभूताधिदेवता सर्वप्रमाणसम्पत्तिः सर्वरोगप्रतिक्रिया ब्रह्माण्डान्तर्बहिर्व्याप्ता विष्णुवक्षो विभूषणी शाङ्करी विधिवक्त्रस्था प्रवरावरहेतुकी हेममाला शिखामाला त्रिशिखा पञ्चमोचना सर्वागमसदाचार मर्यादा यातु भञ्जनी पुण्यश्लोकप्रबन्धाढ्या सर्वान्तर्यामिरूपिणी सामगानसमाराध्या श्रोत्रकर्णरसायनम् जीवलौकैकजीवातुर्भद्रोदारविलोकना तटित्कोटिलसत्कान्तिस्तरुणी हरिसुन्दरी मीननेत्रा च सेन्द्राक्षी विशालाक्षी सुमङ्गला सर्वमङ्गलसम्पन्ना साक्षान्मङ्गलदेवता देहरुद्दीपिका दीप्तिर्जिह्मा पापप्रणाशिनी अर्धचन्द्रोल्लसद्दंष्ट्रा यज्ञवाटी विलासिनी महादुर्गा महोत्साहा महादेवबलोदया डाकिनीत्या शाकिनीत्या साकिनीत्या समस्तजुट् निरङ्कुशा नाकिवन्द्या षडाधाराधिदेवता भुवनज्ञानि निःश्रेणी भुवनाकारवल्लरी। शाश्वती शाश्वताकारा लोकानुग्रहकारिणी। सारसी मानसी हंसी हंसलोकप्रदायिनी। चिन्मुद्रालङ्कृतकरा कोटिसूर्यसमप्रभा। सुखप्राणिशिरोरेखा सददृष्टप्रदायिनी। सर्वसाङ्कर्यदोषग्नी ग्रहोपद्रवनाशिनी। क्षुद्रजन्तुभयग्नी च विषरोगादिभञ्जनी। सदा शान्ता सदा शुद्धा गृहछिद्रनिवारिणी। कलिदोषप्रशमनी कोलाहलपुरस्थिता। गौरीलाक्षणकी मुख्या जघन्याकृतिवर्जिता। मायाविद्यामूलभूता वासवी विष्णुचेतना। वादिनी वसुरूपा च वसुरत्नपरिच्छदा। छान्दसी चन्द्रहृदया मन्त्रस्वच्छन्दभैरवी। वनमाला वैजयन्ती पञ्चदिव्यायुधात्मिका। पीताम्बरमयी चञ्चत् कौस्तुभा हरिकामिनी। नित्या तथ्या रमा रामा रमणी मृत्युभञ्जनी। ज्येष्ठा काष्ठा धनिष्ठान्ता शारङ्गी निर्गुणप्रिया। मैत्रेया मित्रविन्दा च शेष्यशेषकलाशया। वाराणसी वासरता चार्यावर्तजनस्तुता। जगदुत्पत्तिसंस्थान संहारत्रयकारणम्। त्वमम्ब विष्णु सर्वस्वं नमस्तेऽस्तु महेश्वरी। नमस्ते सर्वलोकानां जनन्यै पुण्यमूर्तये। सिद्धलक्ष्मीर्महाकाली महालक्ष्मी नमोऽस्तु ते। सद्यो जातादि पञ्चाग्नि रूपा पञ्चकपञ्चकम्। यन्त्रलक्ष्मीर्भवत्यादि राध्याद्ये ते नमो नमः। सृष्ट्यादिकारणाकार वितत्ते दोषवर्जिते। जगल्लक्ष्मीर्जगन्मातः विष्णुपत्नी नमोऽस्तु ते। नवकोटिमहाशक्ति समुपास्य पदाम्बुजे। कनत्सौवर्णरत्नाढ्ये सर्वाभरणभूषिते। अनन्ता नित्यमहिषी प्रपञ्चेश्वरनायकी। अत्युच्छ्रितपदान्तस्थे परमव्योमनायकी। नाकपृष्ठगताराध्ये विष्णुलोकविलासिनी। वैकुण्ठराजमहिषी श्रीरङ्गनगराश्रिते। रङ्गनायकी भूपुत्री कृष्णे वरदवल्लभे। कोटिब्रह्मादिसंसेव्ये कोटिरुद्रादिकीर्तिते। मातुलुङ्गमयं केठं सौवर्णचषकं तथा। पद्मद्वयं पूर्णकुम्भं कीरञ्च वरदाभये। पाशामङ्कुशकं शङ्खं चक्रं शूलं कृपाणिकाम्। धनुर्बाणौ चाक्षमालां चिन्मुद्रामपि बिभ्रति। अष्टादशभुजे लक्ष्मीर्महाष्टादशपीठगे। भूमिनीलादिसंसेव्ये स्वामिचित्तानुवर्तिनी। पद्मे पद्मालये पद्मी पूर्णकुम्भाभिषेचिते। इन्दिरेन्दिराभाक्षी क्षीरसागरकन्यके। भार्गवी त्वं स्वतन्त्रेच्छा वशीकृतजगत्पतिः। मङ्गलं मङ्गलानां त्वं देवतानां च देवता। त्वमुक्तमोक्तमानां च त्वं श्रेयः परमामृतम्। धनधान्याभिवृद्धिश्च सार्वभौमसुखोच्छ्रया। आन्दोलिकादि सौभाग्यं मत्ते भाति महोदयः। पुत्रपौत्राभिवृद्धिश्च विद्याभोगबलादिकम्। आयुरारोग्यसम्पत्तिरष्टैश्वर्यं त्वमेव हि। पदमेव विभूतिश्च सूक्ष्मा सूक्ष्मतरा गतिः। सदयापाङ्गसन्दत्त ब्रह्मेन्द्रादिपदस्थितिः। अव्याहत महाभाग्यं त्वमेवाक्षोभ्य विक्रमः। समन्वयश्च वेदानामविरोधस्त्वमेव हि। निःश्रेयस्पदप्राप्तिः साधनं फलमेव च। श्रीमन्त्रराजराज्ञी च श्रीविद्याक्षेमकारिणी। श्रीबीजजपसन्तुष्टा ऐं ह्रीं श्रीं बीजपालिका। प्रपत्तिमार्गसुलभा विष्णुप्रथमकिङ्करी। क्लीङ्कारार्थसवित्री च सौमङ्गल्याधिदेवता। श्रीषोडशाक्षरी विद्या श्रीयन्त्रपुरवासिनी। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु ते। पुनः पुनर्नमस्तेस्तु साष्टाङ्गमयुतं पुनः। सनत्कुमार उवाच। एवं स्तुता महालक्ष्मीर्ब्रह्मरुद्रादिभिः सुरैः। नमद्भिरार्तैर्दीनैश्च निस्वद्वैर्भोगवर्जितैः। ज्येष्ठाजुष्टैष्टनिःश्रीकैः संसारात् स्वपरायणैः। विष्णुपत्नी ददौ तेषां दर्शनं दृष्टितर्पणम्। शरत्पूर्णेन्दुकोट्याभ धवलापाङ्गवीक्षणैः। सर्वात् सत्त्वसमाविष्टांश् चक्रे हृष्टावरं ददौ। महालक्ष्मीरुवाच। नाम्नां साष्टसहस्रं मे प्रमादाद्वापि यः सकृत्। कीर्तयेत्तत्कुले सत्यं वसां या चन्द्रतारकम्। किं पुनर्नियमाज्जप्तुर्मदेकशरणस्य च। मातृवत्सानुकम्पाहं पोषकी स्यामहर्निशम्। मन्नामस्तवतां लोके दुर्लभं नास्ति चिन्तितं। मत्प्रसादेन सर्वोऽपि स्वस्वेष्टार्थमवाप्स्यथ। लुप्तवैष्णवधर्मस्य मद्व्रतेष्ववकीर्णिनः। भक्तिप्रपत्तिहीनस्य वन्द्यो नाम्नां जरापि मे। तस्मादवश्यं तैर्दोषैर्विहीनः पापवर्जितः। जपेत् साष्टसहस्रं मे नाम्नां प्रत्यहमदरात्। साक्षादलक्ष्मीपुत्रोऽपि दुर्भाग्योऽप्यलसोऽपि वा। अप्रयत्नोऽपि मूढोऽपि विकलः पतितोऽपि च। अवशात् प्राप्नुयाद् भाग्यं मत्प्रसादेन केवलम्। स्पृहेयमचिराद्देवाः वरदानाय जापिनः। ददामि सर्वमिष्टार्थं लक्ष्मीति स्मरतां ध्रुवम्। सनत्कुमार उवाच। इत्युक्त्वान्तर्दधे लक्ष्मीर्वैष्णवी भगवत्कला। इष्टापूर्तं च सुकृतं भागधेयं च चिन्तितम्। स्वं स्वं स्थानं च भोगं च विजयं लेभिरे सुराः। तदेतत् प्रवदाम्यद्य लक्ष्मीनामसहस्रकम्। योगिनः पठत क्षिप्रं चिन्तितार्थानवाप्स्यथ। गार्गय उवाच सनत्कुमारो योगीन्द्र इत्युक्त्वा स दयानिधिः। अनुगृह्य ययौ क्षिप्रं तांश्च 12 योगिनः। तस्मादेतद्रहस्यं च गोप्यं जप्यं प्रयत्नतः। अष्टम्यां च चतुर्दश्यां नवम्यां भृगुवासरे। पूर्णमास्याममायां च पर्वकाले विशेषतः। जपेत्वा नित्यकार्येषु सर्वान् कामानवाप्नुयात्। इति श्रीस्कन्दपुराणे सनत्कुमारसंहितायां लक्ष्मीसहस्रनामस्तोत्रं सम्पूर्णम्। ॐ तत्सत्।